श्रीमद् वाल्मीकि रामायणं किष्किंधाकांडं पंचमः सर्गः मलयस्थं सुग्रीवम् उपस्थितो हनुमान् मया राघवो ऋष्यमुखं प्रार्थिताविति विनिवेद्य तयोर्वृत्तं न्यवेदित् श्रुत्वा तद्दृष्टः सुग्रीवः परिधृतमानुषवेषो राममुपेत्य सप्रशंसं प्रसारितपाणिर् मया दाग्रहणाय पाणिग्राहं प्रार्थयते। रामः पाणिग्रहणपूर्वकं सुग्रीवं पर्यश्वजत। एवं तयोरग्निसाक्षिके सख्ये निवृत्ते निवेदितस्ववृत्तः सुग्रीवो वालिवधमयाचत। रामस्तं प्रतिजज्ञे ऋष्यमुखात्तु हनुमान् गत्वा तं मलयं गिरिम् आचचक्षे तदा वीरौ कपिराजाय राघवौ अयं रामो महाप्राज्ञ सम्प्राप्तो दृढविक्रम लक्ष्मणेन सह भ्रात्रा रामोऽयं सत्यविक्रमः इक्ष्वाकूनां कुले जातो रामो दशरथात्मजः धर्मे निगतितश्चैव पितुर्निर्देशकारकः राजसूयाश्वमेधैश्च वह्निर्येणाभितर्पितः दक्षिणाश्च ततोत्सृष्टा गावशतसहस्रशः तपसा सत्यवाक्येन वसुधा तेन पालिता सेहितोस्तस्य पुत्रोऽयं रामोऽरण्यं समागतः तस्यास्य वसतोरण्ये नियतस्य महात्मनः रावणेन हृता भार्या सत्वां शरणमागतः भवता सख्यकामौ तौ भ्रातरौ रामलक्ष्मणौ प्रहृष्टा प्रगृह्य चार्चव्यस्वैतौ पूजनीयतमावुभौ। श्रुत्वा हनुमतो वाक्यं सुग्रीवो वानराधिपः भयं च राघवाद्घोरं प्रजगो विगतज्वरः सकृत्वा मानसं रूपं सुग्रीवः प्लवगर्षभः दर्शनीयतमो भूत्वा प्रीत्योवाच च राघवं भवान् धर्मविनीतश्च सुतपः सर्ववत्सलः आख्याता वायुपुत्रेण तत्त्वतो मे भवद्गुणः गुणाः तन्ममैवैष सत्कारो लाभश्चैवोत्तमश्प्रभो यत्त्वमिच्छसि सौहार्दं वानरेण मया सह रोचते यदि मे सख्यं बाहुरेश प्रसारितः गृहातां पाणिना पाणिर्मर्यादा बध्यतां ध्रुवा एतत्तु वचनं श्रुत्वा सुग्रीवस्य सुभाषितं संहृष्टमना हस्तं पीडयामास पाणिनां हृष्टसौहृदमालम्ब्य पर्यश्वजत पीडितं ततो हनुमान् संत्यज्य भिक्षुरूपमरिन्दमः काष्ठयोस्तेन रूपेण जनयामास पावकं दीप्यमानं ततो वह्निं पुष्पैरभ्यर्च्य सत्कृतं तयोर्मध्ये तु सुप्रीतो निदधौ सुसमाहितः ततोऽग्निं दीप्यमानं तौ चक्रतुश्च प्रदक्षिणं सुग्रीवो राघवश्चैव वयस्यत्वमुपागतौ तत सुप्रीतमनसौ तावुभौ हरिराघवौ अन्येन्यमभिवीक्षन्तौ न तु तृप्तिमभिजग्मतुः त्वं वयस्योऽसि हृद्यो मे एकं दुःखं सुखं च नौ। सुग्रीवो राघवं वाक्यम् अमित्युवाच इत्युवाच प्रहृष्टवत् सुग्रीवो राघवं वाक्यं मित्युवाच प्रहृष्टवत् ततः सुपर्णबहुलां भङ्क्त्वा शाकां सुपुष्पितां सालस्यार्तीय सुग्रीवो निशसादस राघवः लक्ष्मणायात संहृष्टो
हनुमान मारुतात्मजः शाकां चंदन वृक्षस्य ददौ परम पुष्पितां ततः प्रहृष्ट सुग्रीवः श्लक्ष्णं मधुरया गिरा प्रत्युवाच तदा रामं हर्षव्याकुलचोलोचनः अहं विनिकृतो राम चरामीह भयार्दितः हृतभार्यो वनेत्रस्तो दुर्गमेतदुपाश्रितः सोऽहं त्रस्तो वने भीतो वसाम युद्धान्तते चेतनः वालिना निकृतो भ्रात्रा कृतवैरश्च राघव वालिनो मे महाभाग भर्या तस्या भयं कुरु भयार्तस्या भयं कुरु कर्तुमर्हसि काकुत्स्थ भयं मेन भवेद्यथा एवमुक्तस्तु तेजस्वी धर्मज्ञो धर्मवत्सलः प्रत्यभाषत काकुत्स्थः सुग्रीवं प्रहसन्निव उपकारफलं मित्रं विदितं मे महाकपे वालिनं तं वदिष्यामि तव भार्यापहारिणम् अमोघः सूर्यसङ्काशा ममे मे निचिताः शराः तस्मिन् वालिनि दुर्वृत्ते निपतिष्यन्ति वेगिताः कङ्कपत्र प्रतिच्छन्ना महेन्द्रा शनि सन्निभाः तीक्ष्णाग्र ऋजुपर्वणः पर्वाणः सरोषा भुजगायिव तमच्च वालिनं पश्य तीक्ष्णैराशिविशोपमैः शरैर्विनिहितं भूमौ प्रकीर्णमिव पर्वतं स तु तद्वचनं श्रुत्वा राघवस्यात्मनोहितं सुग्रीवः परमप्रीतः परमं वाक्यमब्रवी तव प्रसादेन नृसिंहवीर प्रियां च राज्यं च समाप्नुयामहं तथा कुरु त्वं नरदेव वैरिणं यथा न हिंसात्स पुनर्ममाग्रजं सीता कपीन्द्रक्षणदाचराणां राजीव हेम ज्वलप्नोपया नोपमानी सुग्रीव राम प्रणय प्रसंगे वामानि नेत्राणि समं स्फुरन्ति इत्याश्रये श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये किष्किन्धाकाण्डे पञ्चमः सर्गः।